ओम आभोजतम योगवस्थान ओर्जेत धातना महेरणाय चक्षसे योगश्रवतमोरदस्तस्य पादये ग्रहणः उषतेरिव मातरः तस्मा अनङ्गमाभोजस्यक्षयाय जिन्वथा आपोजनयथाजनः देवस्थित्वासविदप्रसवे अश्विनोर्बाहुभ्याम् ओष्णोस्ताभ्याम् अश्विनोर्भेषध्येन एषे ब्रह्मवर्चसा यापि चिञ्चामि देवस्थित्वासविदप्रसवे अश्विनोर्बाहुभ्याम् ओष्णोस्ताभ्याम् सरस्वत्ये वेषध्येन वीर्यायान्याध्यायापि चिञ्चामि देवस्थित्वासविदप्रसवे अश्विनोर्बाहुभ्याम् ओष्णोस्ताभ्याम् इन्द्रस्येन्द्रियेण श्रिये यशसे बलायापि चिञ्चामि त्रिपदादिवमुञ्चतो त्रिपदादिवेन्मुवचानः सिंहस्नाद्विमलादिव भूतम् पवित्रेणैव ज्यम् आवशृण्वन्तु मेन सह भोद्भवस्व भोद्भवस्व भो